ॐ श्रीगुरुभ्यो नमः। नारायणीयं दशकं 2 थर्ड श्लोकम्। यत्त्रैलोक्य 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 महीयसोऽपि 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 महितं महितं यत्त्रैलोक्य महीयसोऽपि महितं यत्त्रैलोक्य महीयसोऽपि महितं यत्त्रैलोक्य महीयसोऽपि महितं सम्मोहनं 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 मोहनात् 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 सम्मोहनं मोहनात् सम्मोहनं मोहनात् यत्त्रैलोक्यमहीयसोऽपि महितं यत्त्रैलोक्यमहीयसोऽपि महितं यत्त्रैलोक्यमहीयसोऽपि महितं सम्मोहनं मोहनात् सम्मोहनं मोहनात् सम्मोहनं मोहनात् यत्त्रैलोक्यमहीयसोऽपि महितं सम्मोहनं मोहनात् यत्त्रैलोक्यमहीयसोऽपि महितं सम्मोहनं मोहनात् यत्त्रैलोक्यमहीयसोऽपि महितं सम्मोहनं मोहनात् कान्तं कान्ति कान्तं कान्ति कान्तं कान्ति निधानतोऽपि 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 कान्तं कान्ति निधानतोऽपि कान्तं कान्ति निधानतोऽपि कान्तं कान्ति निधानतोऽपि मधुरं माधुर्य मधुरं माधुर्य मधुरं माधुर्य धुर्यादपि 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 मधुरं माधुर्य धुर्यादपि मधुरं माधुर्य धुर्यादपि मधुरं माधुर्य धुर्यादपि कान्तं कान्ति निधानतोऽपि कान्तं कान्ति निधानतोऽपि कान्तं कान्ति निधानतोऽपि मधुरं माधुर्य धुर्यादपि मधुरं माधुर्य धुर्यादपि मधुरं माधुर्य धुर्यादपि कान्तं कान्ति निधानतोऽपि मधुरं माधुर्य धुर्यादपि कान्तं कान्ति निधानतोऽपि मधुरं माधुर्य धुर्यादपि कान्तं कान्ति निधानतोऽपि मधुरं माधुर्य धुर्यादपि यत्त्रैलोक्यमहीयसोऽपि महितं सम्मोहनं मोहनात् कान्तं कान्ति निधानतोऽपि मधुरं माधुर्य धुर्यादपि यत्त्रैलोक्यमहीयसोऽपि महितं सम्मोहनं मोहनात् कान्तं कान्ति निधानतोऽपि मधुरं माधुर्य धुर्यादपि यत्त्रैलोक्यमहीयसोऽपि महितं सम्मोहनं मोहनात् कान्तं कान्ति निधानतोऽपि मधुरं माधुर्य धुर्यादपि सौन्दर्य उत्तरतः सौन्दर्य उत्तरतः सौन्दर्य उत्तरतः अपि सुन्दरतरम् अपि सुन्दरतरम् अपि सुन्दरतरं सौन्दर्योत्तरतोऽपि सुन्दरतरं सौन्दर्योत्तरतोऽपि सुन्दरतरं सौन्दर्योत्तरतोऽपि सुन्दरतरं त्वद्रूपं त्वद्रूपं त्वद्रूपम् आश्चर्यतोऽपि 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 त्वद्रूपम् आश्चर्यतोऽपि
त्वद्रूपम् आश्चर्यतोऽपि त्वद्रूपम् आश्चर्यतोऽपि सौन्दर्योत्तरतोऽपि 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 सुन्दरतरं त्वद्रूपं सुन्दरतरं त्वद्रूपं सुन्दरतरं त्वद्रूपम् आश्चर्यतोऽपि आश्चर्यतोऽपि सौन्दर्योत्तरतोऽपि सुन्दरतरं त्वद्रूपम् आश्चर्यतोऽपि सौन्दर्योत्तरतोऽपि सुन्दरतरं त्वद्रूपम् आश्चर्यतोऽपि सौन्दर्योत्तरतोऽपि सुन्दरतरं त्वद्रूपम् आश्चर्यतोऽपि आश्चर्यं भुवने आश्चर्यं भुवने आश्चर्यं भुवने न कस्य कुतुकं न कस्य कुतुकं न कस्य कुतुकं पुष्णाति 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 न कस्य कुतुकं पुष्णाति न कस्य कुतुकं पुष्णाति न कस्य कुतुकं पुष्णाति विष्णो विभो विष्णो विभो विष्णो विभो आश्चर्यभुवने न कस्य कुतुकम् आश्चर्यं भुवनेन कस्य कुतुकम् आश्चर्यं भुवनेन कस्य कुतुकं पुष्णाति विष्णो विभो पुष्णाति विष्णो विभो पुष्णाति विष्णो विभो आश्चर्यं भुवनेन कस्य कुतुकं पुष्णाति विष्णो विभो आश्चर्यं भुवनेन कस्य कुतुकं पुष्णाति विष्णो विभो आश्चर्यं भुवनेन कस्य कुतुकं पुष्णाति विष्णो विभो सौन्दर्योत्तरतोऽपि सुन्दरतरं त्वद्रूपमाश्चर्यतोऽपि सौन्दर्योत्तरतोऽपि सुन्दरतरं त्वद्रूपम् आश्चर्यतोऽपि सौन्दर्योत्तरतोऽपि सुन्दरतरं त्वद्रूपमाश्चर्यतोऽपि आश्चर्यं भुवनेन कस्य कुतुकं पुष्णाति विष्णो विभो आश्चर्यं भुवनेन कस्य कुतुकं पुष्णाति विष्णो विभो आश्चर्यं भुवनेन कस्य कुतुकं पुष्णाति विष्णो विभो यत्त्रैलोक्यमहीयसोऽपि महितं सम्मोहनं मोहनात् यत्त्रैलोक्यमहीयसोऽपि महितं सम्मोहनं मोहनात् यत्त्रैलोक्यमहीयसोऽपि महितं सम्मोहनं मोहनात् कान्तं कान्तिनिधानतोऽपि मधुरं माधुर्यधुर्यादपि कान्तं कान्तिनिधानतोऽपि मधुरं माधुर्यधुर्यादपि कान्तं कान्तिनिधानतोऽपि मधुरं माधुर्यधुर्यादपि सौन्दर्योत्तरतोऽपि सुन्दरतरं त्वद्रूपमाश्चर्यतोऽपि सौन्दर्योत्तरतोऽपि सुन्दरतरं त्वद्रूपमाश्चर्यतोऽपि सौन्दर्योत्तरतोऽपि सुन्दरतरं त्वद्रूपम् आश्चर्यतोऽपि आश्चर्यं भुवनेन कस्य कुतुकं पुष्णाति विष्णो विभो आश्चर्यं भुवनेन कस्य कुतुकं पुष्णाति विष्णो विभो आश्चर्यं भुवनेन कस्य कुतुकं पुष्णाति विष्णो विभो यत्त्रैलोक्यमहीयसोऽपि महितं सम्मोहनं मोहनात् कान्तं कान्तिनिधानतोऽपि मधुरं माधुर्यधुर्यादपि सौन्दर्योत्तरतोऽपि सुन्दरतरं त्वद्रूपमाश्चर्यतोऽपि आश्चर्यं भुवनेन कस्य कुतुकं पुष्णाति विष्णो विभो यत्त्रैलोक्यमहीयसोऽपि महितं सम्मोहनं मोहनात् कान्तं कान्तिनिधानतोऽपि मधुरं माधुर्यधुर्यादपि सौन्दर्योत्तरतोऽपि सुन्दरतरं त्वद्रूपमाश्चर्यतोऽपि आश्चर्यं भुवनेन कस्य कुतुकं पुष्णाति विष्णो विभो यत्त्रैलोक्यमहीयसोऽपि महितं सम्मोहनं मोहनात्
कान्तं कान्तिनिधानतोऽपि मधुरं माधुर्यधुर्यादपि सौन्दर्योत्तरतोऽपि सुन्दरतरं त्वद्रूपमाश्चर्यतोऽपि आश्चर्यं भुवनेन कस्य कुतुकं पुष्णाति विष्णो विभो यत्रैलोक्यमहीयसोऽपि महितं सम्मोहनं मोहनात् कान्तं कान्तिनिधानतोऽपि मधुरं माधुर्यधुर्यादपि यत्रैलोक्यमहीयसोऽपि महितं सम्मोहनं मोहनात् कान्तं कान्तिनिधानतोऽपि मधुरं माधुर्यधुर्यादपि यत्रैलोक्यमहीयसोऽपि महितं सम्मोहनं मोहनात् कान्तं कान्तिनिधानतोऽपि मधुरं माधुर्यधुर्यादपि सौन्दर्योत्तरतोऽपि सुन्दरतरं त्वद्रूपमाश्चर्यतोऽपि आश्चर्यं भुवनेन कस्य कुतुकं पुष्णाति विष्णो विभो सौन्दर्योत्तरतोऽपि सुन्दरतरं त्वद्रूपमाश्चर्यतोऽपि आश्चर्यं भुवनेन कस्य कुतुकं पुष्णाति विष्णो विभो सौन्दर्योत्तरतोऽपि सुन्दरतरं त्वद्रूपमाश्चर्यतोऽपि आश्चर्यं भुवनेन कस्य कुतुकं पुष्णाति विष्णो विभो यत्रैलोक्यमहीयसोऽपि महितं सम्मोहनं मोहनात् कान्तं कान्तिनिधानतोऽपि मधुरं माधुर्यधुर्यादपि सौन्दर्योत्तरतोऽपि सुन्दरतरं त्वद्रूपमाश्चर्यतोऽपि आश्चर्यं भुवनेन कस्य कुतुकं पुष्णाति विष्णो विभो यत्रैलोक्यमहीयसोऽपि महितं सम्मोहनं मोहनात् कान्तं कान्तिनिधानतोऽपि मधुरं माधुर्यधुर्यादपि सौन्दर्योत्तरतोऽपि सुन्दरतरं त्वद्रूपमाश्चर्यतोऽपि आश्चर्यं भुवनेन कस्य कुतुकं पुष्णाति विष्णो विभो